पुष्प आसनम ताम आवह जात वेदो लक्ष्मी मरभगामिनी यस्यां हिरण्यमिन्द्रियं कामश्रम पुरुषाणः ओम तंत्रिकाय नमो नमः पुष्पासनं समर्पयामि ओम पाद्यं ओम अश्वपूर्वां प्रथमद्यां हस्तिनाद प्रबोधिनीं श्रियं देवीं उपवेशिवादेवी योगदाम् ओम पाद्योपाद्यं समर्पयामि ओम तंत्रिकाय नमो नमः अर्घ्यम् ओम काम सोस्मितां हिरण्यप्रकारामादां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वशीर्षयम्मा हस्त्योर्घ्यं समर्पयामि भगवती श्री दुर्गादेवी नमो नमः आचमनीयं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारक्तां पद्मनेमिं शरणमहं प्रपद्ये अलक्ष्मीं शरणां प्रणौमि भगवती राजराजेश्वरी नमो नमः आचमनीयं समर्पयामि स्नानम् ओम पंचनद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पञ्चधातु देशे भवत्सरिता दुर्गायै नमो नमः सर्वाङ्गे च स्नानं समर्पयामि दुग्धस्नानम् ओम पयः पृथिव्यां पय ओघरि गोमयो दिव्यं दर्क्षे पयोधाः वयस्पति प्रदिशः सन्तोमश्चं दुग्धस्नानं समर्पयामि दुग्धस्नानान्ते शुद्धोदकस्नानं समर्पयामि दुर्गायै नमो नमः दधिस्नानम् ओम दधिग्रावणो अकारिकं जिष्णो वर्षसिपाजिनः सुरभिनो मुखाकर्तन आयो मुखितारिघना दुर्गायै नमो नमः दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि गृहस्नानम् ओम घृतं घृतपावानः विगतवसां वसापावानः शिवान्तरिकस्य अभिरति स्वाहा शिशः प्रतिशः अतिशः स्वाहा ओम दुर्गायै नमो नमः गृहस्नानं समर्पयामि गृहस्नानान्ते शुद्धोदकस्नानं समर्पयामि दुर्गायै नमो नमः मधुस्नानम् ओम मधुपादारिताय मधुशरं सन्नवः मातृन्नः संपोखरिः मनकमुदो कथं मधुपादारितः मधुयोगसनादया मधुमानो मनपदमधुमा मधुसूरः मानवीर्गावो भवन्तु नः भगवती श्रीराजराजेश्वरी नमो नमः दुर्गायै नमो नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि शर्करास्नानम् ओम अपागुरसमुद्वयसकुं सूर्ये संतक्तुं समाहितम् अपागुरसस्यजो रससंभो गृह्णामृतममुपय अगृहीतो सिन्द्रायित्वाजुष्टतमम् शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि दुर्गायै नमो नमः पञ्चामृतस्नानम् ओम जन्मधुनो मधुरं परमगुं रूपमन्नाद्यं मादेनाहं मधुनो मधुरेण परमेण रूपेणान्नाद्येन परमो मधुर्यो अन्नादोसानि दुर्गायै नमो नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानान्ते शुद्धोदकस्नानम् ओम शुद्धबालः सर्वशुद्धबालो मणिबालसः आश्विनाः श्वेतः श्वेताक्षो रुणसे रुद्राय पशुपतये कर्णाजामा अवृता रौद्रानभोरूपाः पारजन्याः शुद्धोदकस्नानं समर्पयामि अथाभिषेकं च कुर्यात् बालरवि ज्योतिमिन्दो किरीटां तुङ्गकुचां नयनत्रययोक्तां स्मेरमुखीं वरदां पुष्पाशां भीतिकरां प्रभजे भुवनीशिम् ओम दुर्गायै नमो नमः शक्रादयः सुरगणा निहते दिवीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या
तां तुष्टुमुः प्रणतिनम्रशिरोधरांसा वाग्भीर्हर्षपुलकोद्गमचारुदेहः देव्या यया ततमिदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्मविदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहर्षण हि वक्तमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभवयसमतिं करोतु या श्रीः स्वयं सुकृतिना भवनेष्वलक्ष्मीः पापात्मनां कृतधियामृतयेषु बुद्धिः श्रद्धा सदां कुलजना प्रभवस्य लज्जा तां त्वां नतस्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणादिषु हेतुः समस्तजगतां त्रिगुणाभिदोषिर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूता मव्याकृता हि परमा प्रकृते स्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मगेषु देवी स्वासिवे पितृगणस्य च प्रीतिहेतु रुच्चारसे त्वमत एव जने स्वधा च या मुक्तिहेतुर्विचिन्त्य महाव्रता त्वं मभ्यस्यसे सुनियतेन्द्रियतत्त्वसारे मोक्षादिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलार्घ्यजुषां निधाना मुदगीधरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमा गृहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गा श्रीदुर्गभवसागरनवरसङ्गा श्रीकेटभारहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशत्सहायममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्ररितमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकलाल मध्यञ्च शाङ्खसदृशविजन्न सद्यः प्राणान् मुमोच महिषास्तदतीव चेत्रं केचिव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवति कुलानि विज्ञातमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मला जनपदेषु ददानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृत्तात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माणि यत्यादृता प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रये विफलदाननुदेवितेन दुर्गे स्मृता हरसि वेतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यलोकमयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्थचित्ता एभिर्हतैर्जगदुपेति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नो न महितान् विनयंसि देवि दृष्ट्वैव किं न भवति प्रकरोति भस्मा सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिभवोऽपि शस्त्रपूता इत्थं
स्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शोलाग्रकान्तिमिव हेनदृशो सुराणां जन्यागता विलमशुम्भदिन्दुखण्ड्या योग्याननं तव विलोकयतां तदेतं दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदैतदविचिन्त्यमतुल्यमल्यै वीरं च हन्त्रिहृददेव पराक्रमाणां वैरीष्वपि प्रकटितेव दया त्वेदं केनोपमा भवतु ते स पराक्रमस्य रूपं च शत्रुभयकारतिहारि कुत्र चित्ते कृपा समरणे स्फुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेदमखिलं त्रिपुराशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमाप्यपास्ता मस्माकमुन्मदसुरा रिभवं नमस्ते मस्माकमुन्मदसुरा रिभवं नमस्ते भगवती श्रीराजराजेश्वरी नमो नमः दुर्गायै नमो नमः महाभिषेकं समर्पयामि देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर् जगतोऽखिलस्य प्रसीद विश्वेश्वरि पायिमेषं ईश्वरी देवी चराचरस्य त्वमीश्वरी